श्रीगुरुभ्यो नमः हरिः ओम्। श्रीमन्नारायणीयं 37వ दशकं। शान्त्रानन्दतनोहरे ननुपुरा दैवाशुरे शङ्करे द्वत्कृताभिघर्मशेषवशतो ये तेन यादा गतिं देशाम्बूदलजन्मनां दिदिभुवां भारेण दूरादिता भूमिप्रापविरञ्जमाश्रितपदं देवैपुरैवागतैः हाहादूजनभूरि भारमदितां पातोनितौ पादुकां एतां पालय हन्त मे विवशतां सम्पृश्य देवानि माम् इत्यादि प्रशुरप्रलाभविवशामालोक्य दादा महिं देवानां वदवानि वीक्ष्य भरितो दद्यौ भवन्तं हरे ऊचे शाम्बुजभूरमूनयिषुरा सत्यं धरित्या वचो नन्वस्या भवतां च रक्षणवितौ दक्षो हि लक्ष्मीपतिः सर्वे सर्वपुरस्सरा वयमितो गत्वा भयोवारिधिं नत्वा तं स्तुमहे जवादिदिभ्ययूः सागं दवागेतनं दे मुक्तानिलशालिदुग्धजलते स्थिरं गदा शङ्गताः यावद्वत्पदचिन्तनैकमनसद्धावर्षपातो जबुः द्वत्वाचं हृदये निशम्य सकलान् आनन्दयन् वूचिवान् आख्यातः परमात्मना स्वयमहं वाक्यं ददागर्ण्यधां जाने दीनदशामहं दिविशदां भूमेश्य भीमैर्नृपैः तस्यैपाय भवामि यादवकुले सोऽहं समग्रात्मना देवावृष्णिकुले भवन्तु कलया देवाङ्गनाश्रावणौ मत्स्यैवार्तमिति त्वदीयवचनं पातो जपूरुचिवान् श्रुत्वा कर्णरसायनं तव वच सर्वेषु निर्वापित स्वान्तेष्वीशगतेषु तावक कृपा भूयुष तृप्तात्मसु विख्याते मथुरापुरे किल भव सानित्यपुण्योत्तरे धन्यं देवकनन्दनामुत राजा ससूरात्मजः उद्वाहावसितौ तदीयसखजः कंसोदसम्मानयन् एतौ सूततया गदवधिरते स्व्योमोत्तया त्वद्गिरा अस्यास्त्वामधिदुष्टमष्टमसुदो हन्तेदि हन्तेरितः सन्त्रासात् सदुहन्तु मन्दिकगदां धन्वीं कृपानिमदात् गृह्णानश्चिकरेषु तां कलमदिः सौरेश्चिरं श्वात्वनैर्नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोदयादो गृहानात्यं ध्वस्सगजं तदार्पितवपि स्नेहेन नाहन्यसौ दुष्टानामपि देवभुष्टकरुणा दृष्टा हि धीरे गदा धावत्वन्मनसैव नारदमुनिः प्रोचे स भोजेश्वरं यूयं नन्वसुरासुराश्च यदवो जानासि किं न प्रभो मायावी सगरिर्भवद्वद कृते भावीशुरप्रार्थनात् इत्याकर्ण्ययदूनदूधुनदसौ सौरेशसूनूनहन् प्राप्ते शब्दमकर्गर्भधामहिपतौ द्वत्प्रारणान् मायया नीते माधवरोहिणीं त्वयमिभोः सच्चित्सुगैकात्मकः देवक्या जडरं विविचित विभो स्मस्तूयमानासुरैर्षत्वं कृष्ण विधूय रोकपटलीं भक्तिं परां देहि मे। श्रीहरे नमः।